श्रीगुरुभ्यो नमः। श्री सूर्यस्तुतिः। नमः सूर्यस्वरूपाय प्रकाशात्मस्वरूपिणे भास्कराय नमस्तुभ्यं तथा दिनकृते नमः। शर्वरीहेतवे चैव सन्ध्याज्योत्स्नाकृते नमः। त्वं सर्वमेतद्भगवन् जगदुद्भ्रमता त्वया भ्रमत्या विद्धमखिलं ब्रह्माण्डं सचराचरं त्वदंशुभिरिदं स्पृष्टं सर्वं संजायते शुचि क्रियते त्वत्करैः स्पर्शाज्जलादीनां पवित्रता होमदानादिको धर्मो नोपकाराय जायते ज्ञानैकधामभूताय निर्धूततमसे नमः। शुद्धज्योतिस्वरूपाय विशुद्धाय मलात्मने वरिष्ठाय वरेण्याय परस्मै परमात्मने नमोऽखिलजगद्व्यापिस्वरूपाय आत्ममूर्तये तावद्यावन्न संयोगी जगदेतत्त्वदंशुभिः ऋचस्ते सकलाह्येता यजूंष्येतानि चान्यतः सकलानि च सामानि निपतन्ति त्वदड्गतः ऋग्मयस्त्वं जगन्नाथ त्वमेव च यजुर्मयः यतः साममयश्चैव ततो नाथ त्रयीमयः त्वमेव ब्रह्मणो रूपं परं च परमेव च मूर्तामूर्तस्तथा सूक्ष्मः स्थूलरूपस्तथा स्थितः निमेषकाष्ठादिमयः कालरूपः क्षयात्मकः प्रसीद स्वेच्छया रूपं स्वतेजः शमनं कुरु इदं स्तोत्रवरं रम्यं श्रोतव्यं श्रद्धया नरैः शिष्यो भूत्वा समाधिस्थो दत्त्वा देयं गुरोरपि न शून्यभूतैः श्रोतव्यमेतत्तु सफलं भवेत् सर्वकारणभूताय निष्ठायै ज्ञानचेतसाम् इति श्रीमार्कण्डेयपुराणे सूर्यस्तुतिः सम्पूर्णं शुभम्।